विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादो धर्मपुरुगा पादोषेहा भवपुनः ततो विराजायत विराजो च तपश्चात् भूमिर्मतो तस्मात् ज्ञातसबहुवः संप्रीतं बृहदाज्यं पशुवस्ताशे वायव्यारण्या बोले जो ओम भूर्भुवः स्वः शांति कलशाय वरुणाद्या गणेशादि मातृकेभ्यो सूर्यादि पंचदेवताभ्यो नवग्रहेभ्यो आवाहित सर्वेभ्यो देवेभ्यो देवीभ्यां नमः। इदं पादयो पाद्यं हस्तयोर अर्घ्यं मुखे आचमनीयं च स्नानीयं जलं समर्पयामि। चारि बेर। पञ्चधा स्वते भव सरिता पञ्चामृतं मया नीतं पयोदधीघृतं मधु शर्करा च समायुक्ता स्नानार्थं प्रतिगृह्यताम्। भूर्भुवः वरुणाद्या गणेशादि मातृकेभ्यो सूर्यादि पंचदेवताभ्यो नवग्रहेभ्यो आवाहित सर्वेभ्यो बजे देवेभ्यो देवीभ्यां नमः। पंचामृत स्नानीयं समर्पयामि। अपन अपन पूजा जल कर दियो ही कर दियो। हाँ। आप गंगा जल। गंगा जल। गंगा जल लिया। हरि शुद्ध बालः सर्वशुद्ध बालो मणिबाल श्रेतः श्रेताक्षो अरुणस्ते रुद्राय पशुपतये करणाय अवलिप्ता रौद्रा तवोरूपा पार्जन्या। बोलो ओम भूर्भुवः स्वः शांति कलशाय वरुणाद्या गणेशादि मातृकेभ्यो सूर्यादि पंचदेवताभ्यो नवग्रहेभ्यो आवाहित सर्वेभ्यो देवेभ्यो देवीभ्यां नमः। शुद्धोदक स्नानीयं जलं समर्पयामि। हाथ से जल नहीं चढ़ाबऽ बाबू। हाथ से जे जल चढ़बै छ तऽ जल जे नाखून से स्पर्श होइ छै तऽ ओ जल अशुद्ध भऽ जाइ छै। ताहि दुआरे फूल से या तऽ फूल से लगा कऽ अर्घा, नहि छै तऽ फूल से, नहि तऽ चम्मच से जल चढ़ाबऽ। फूल में लगा। आब वस्त्र के टुकड़ा लऽ लिअ। वस्त्र नहि अछि तऽ फूल लऽ लिअ। हरे ओम युवा सुवासाः परवीता आगत सौश्रेयान् भवति जायमानः तं वीरास कवयः उनयन्ति स्वाभ्यो मनसा देवयन्तः शीतवातोष्णसङ्क्राणं लज्जया रक्षणं परम् देहालङ्कार मनः वस्त्रं शान्तिं।